ஸ்ரீ குருவாயூரப்பன் திருவடிகளே சரணம். 16வது தசகத்திலிருந்து 20வது தசகம் வரை இன்று பாராயணம் செய்யலாம். தசகம் 16. தக்ஷோ விரிஞ்ச தனயோத மனோஸ்தனூஜாம் லப்த்வா பிரசூதிமிக ஷோடச சாபகன்யாஹ धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिसे त्वदंसे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसकं महितानुभावं यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौगाः दैत्यं सहस्रकवचं कवचैपरीतं साहस्रवत्सरतपः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम् अन्वाचरन्नुपतिसन्नभिमोक्षधर्मम् त्वं भ्रातृमान् बदरिकाश्रम मध्यवात्सीः शक्रोत ते समतपोपल निस्सहात्मा दिव्याङ्गना परिवृदं प्रजिगायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविसिकैः विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाद जगदे मृदुहासभाजा विद्यालमङ्गजवसन्तसुराङ्गनावो मन्मानसन्त्विक जुषद्वम् इति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामतैषां प्रातर्षयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलै किल मोहमापुः दत्तां त्वया च जगृहुस्त्रभयैव सर्वा स्वर्वासि गर्वसमनीं पुनरूर्वशीं ताम् दृष्ट्वोर्वशीं तव कदाञ्च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमस्यात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरदिलालनयारजोऽन्तो नाद्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव सर्वं यज्ञे च वैरभिसुने स्वसुधां व्यमानीत् क्रुद्धे समर्थितमकः सदुकृप्तशीर्षः देवप्रसादितहरादत लब्ध जीवः त्वत्पूरितकृतुवरः पुनरापशान्तिं सत्त्वं प्रशान्तिकर पाहि मरुत्पुरेश. दशकं 17. उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगदिः शरणं गताभूत् अङ्गे पितुः सुरुचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीति सुतोदिरोक्ष्यन् आचिक्षिपे किल शिशुशुधरां चुरुच्या दुस्सन्ध्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति धारवस्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बां सापि स्वकर्मगतिः सन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस
आकर्ण्यशोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्णहृदये नगरीं गतेन श्रीनारदेन परिशान्वित चित्तवृत्तौ बालस्त्वदर्पितमनाक्रम वर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच्वसिते दिगन्ते देवार्तितस्त्वमुदयत्करुणार्द्रचेताः त्वत्रूपचित्रसनिलीनमते पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः त्वद्दर्शनप्रमथभारतरङ्गितं तं दृग्भ्यां निमग्नमिव रूपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे सम्पृष्टवानसिदरेण तदादरेण तावत् विभोत विमलं प्रणुवन्तमेन मा भाषदास्त्वमवगम्य ददीयभावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्यूचुषि त्वयि गते नृपनन्दनोऽसौ आनन्दिता किल जनो नकरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देवनिहते पुनरुद्यमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या सान्ध्या प्रसन्नहृदया धनदादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातो मात्रा समं ध्रुवपते मुदितो यमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वं वातालयाधिपनिरुन्धि ममामयौगान् दशकं 18 जातस्य ध्रुवकुल एव तुङ्गकीर्ते अङ्गस्य व्यजनिसुतः सवेन नामा यद्दोषव्यतितमति स राजवर्यः त्वत्पादे निहितमना वनं गतोऽभूत् आपोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनिहितकठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव याजनानि अयं न्यरौत्सीत् सम्प्राप्ते हितकथनाय तापशौगे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभतसाम् अनायिवेनः तन्नासात्कलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्तागे परिमदिता तदोतरुण्डात् दोर्दण्डे परिमदिते त्वमाविरासीः विख्यातप्रतुरिति तापसोपदिष्टैः सूताद्यै परिणुतभावि भूरिवीर्यः वेनात्या कपलितसम्पदं धरित्रीम् आक्रान्तां निजतनुषा समामकार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः
देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्तं सुरभितनु अदूदुहस्त्वम् आत्मानं यजति मकैस्त्वयि त्रिधामन् आरब्धे सततमवाजिमेधयागे स्पर्धालुशतमकयेत्य नीचवेषो कृत्वा स्वं दव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुर्ति वाजिनं हरन्तं वह्नौ तं मुनिवर मण्डले जुहोषौ वृन्दाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुम् ऐक्षदा स्वयं स्वम् तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिनिवहं हितानि शंसन् ऐक्षिष्टाशनकमुखान् मुनीन् पुरस्तात् विज्ञानं शनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौगं प्रशमय वातगेहवासिन् दशकं 19 पृतोस्तु नप्ता पृथुधर्मकर्मटः प्राचीनबर्हिर्युवतौ शतधृतौ प्रचेतसो नाम सुचेतसस्सुतान् अजीजनत्वत्करुणाङ्गुरानिव पितुः शुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवत्तीर्थमिदं समागतो भवो भवत्सेवकदर्शनाद्धृतः प्रकाशमासाद्य पुरप्रचेतसाम् उपाधिसद्भक्ततमस्तवस्तवम् स्तवं जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वाद रसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषा मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शिदात्मा भवतात्मतां ययौ कृपाबलेनैव पुरप्रचेतसां प्रकाशमागा पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुतञ्चितयुतिः प्रचेतसां तावत् अयाचतामपि त्वमेव कारुण्यभरात्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यतेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् कृधा दहन्तो द्रिहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यतां त्वतुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च
सुतं कृताद्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविदः त्वमीशवातालयनाथ पाहि माम्. दशकं 20. प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेत्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभीष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधाबर्हिषि विश्वमूर्ते नाभिप्रियाया मतमेरुदेव्यां त्वमंसदो भूऋषभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविदाशेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदं ते इन्द्रस्त्वदुद्गर्षकृदादमर्षात् बवर्षनास्मिन् अजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेन व्यदधासु वर्षं जितेन्द्रदत्तां कमनीं जयन्तीम् अतोद्वहन् आत्मरताशयोभिः अजीजनस्तत्र शतं तनूजान् येषां क्षिदीशो भरदोग्रजन्मा न वा भवन्योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्रास्तपोबलाद्भूसुर भूयमीयुः उक्त्वा सुदेव्योत मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गत पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृत्स्नां महीम् अहीनात्मरसाभिलीनः शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाभ्यपरं स्वरूपं दवाहृदाङ्गकुटकाचले त्वं तापान् ममापाकुरुवातनाथ. श्री गुरुवायूरप्पन् तिरुवडिगळे चरणम्.